अक्षरपुरुषोत्तमाय नमः। श्री स्वामिनारायण महापूजा। अथ श्री स्वामिनारायण महापूजा विधिः। मङ्गलम्। घृतदीपं प्रज्वाल्य धूपशलाकां च प्रज्वाल्य मंगलमाचरेत्। घीनो दीवो तथा अगरबत्ती प्रगटावी मंगलाचरण करिए। स्वामिनारायणं साक्षात् अक्षरपुरुषोत्तमम् महापूजा समारंभे नमामि भक्तिभावतः। वन्दे श्रीपुरुषोत्तमं च परमं धामाक्षरं ज्ञानदम्। वन्दे प्रागजिभक्तमेवमनघम् ब्रह्मस्वरूपं मुदा। वन्दे यज्ञपुरुषदासचरणम् श्रीयोगिराजं तथा। वन्दे श्रीप्रमुखं महन्तगुणिनम् मोक्षाय भक्त्या सदा। आचमनम्। जमणा हाथमां जळ लई 3 વાર आचमन करो। ओम अवतारिणे श्री स्वामिनारायणाय नमः। ओम श्री अक्षरपुरुषोत्तमाय नमः। ओम श्री ब्रह्मस्वरूप गुरुभ्यो नमः। हस्तप्रक्षालनम्। हाथ धोई नाखो। प्राणायामः। शांतिपाठः। हवे हाथ जोड़ी सदा सर्वत्र अने सर्व प्रकारे शांति थाय ते माटे अक्षर पुरुषोत्तम महाराजनी प्रार्थना करिए। दिव्यां शांतिं परां शांतिं शांतिं हि शाश्वतीं ध्रुवां तनोतु सहजानन्दः सर्वत्र सर्वथा सदा। हरिः ओम्। द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः साम शान्तिरेधि। जतो यतः समीहसे ततो नो अभयं कुरु। शन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः। विश्वानि देव सवितर्दुरिता निपरासुव झद्भद्रन्तन्न आसुव। ॐ शान्तिः शान्तिः शान्तिः। सुशान्तिर्भवतु सर्वारिष्टशान्तिर्भवतु। स्वस्ति वाचनम्। अक्षर पुरुषोत्तम महाराज ने चांदलो करी यजमानोना कपाळमां चोखा सहित कुमकुमनो अथवा चंदननो चांदलो करो। मनसि राजतां स्वस्ति स्वस्ति वचसि कर्मणि भूयात् स्वस्तिमयं सर्वं स्वामिनारायण प्रभो। कंकणबंधनम्। अक्षर पुरुषोत्तम महाराजनी प्रसादीभूत नाडाछड़ी यजमानोना जमणा कांडे बांधो। दुःखबन्धमपाकर्तुम् सुखबन्धाप्तये पुनः धर्मबन्धमयं सूत्रम् मणिबन्धे सुबध्यते। आज्ञया बध्यसे नूनम्
निष्ठया बध्यसे तथा भक्त्या त्वं बध्यसे नित्यम् अक्षरपुरुषोत्तमे अक्षरपुरुषोत्तमाभिवन्दनम्। जमणा हाथमा पुष्प तथा चोखा राखो। सर्वान्तर्यामिणं वन्दे सर्वकारणकारणं स्वामिनारायणं दिव्यम् अक्षरपुरुषोत्तमम्। सर्वावतारिणं वन्दे दयालुं शान्तिदायकम्। वन्दे मोक्षकरं नित्यम् अक्षरपुरुषोत्तमम्। भक्तिलभ्यमहं वन्दे वन्देऽहं भक्तवत्सलम्। प्रत्यक्षं मिलितं साक्षात् अक्षरपुरुषोत्तमम्। ब्रह्माक्षरं गुरुं वन्दे सहजानन्दधारिणम्। अक्षतैर्विविधैः पुष्पैर्वन्देऽहं भक्तिभावतः। ॐ श्री परब्रह्मपुरुषोत्तमाय भगवते श्री स्वामिनारायणाय नमो नमः। ॐ श्री अक्षरपुरुषोत्तममहाराजाय नमो नमः। ॐ श्री गुणातीतानन्दस्वामी महाराजाय नमो नमः। ॐ श्री भगतजी महाराजाय नमो नमः। ॐ श्री शास्त्रीजी महाराजाय नमो नमः। ॐ श्री योगीजी महाराजाय नमो नमः। ॐ श्री प्रमुखस्वामी महाराजाय नमो नमः। ॐ श्री महन्तस्वामी महाराजाय नमो नमः। ॐ श्री सकलाक्षरमुक्तेभ्यो नमो नमः। अक्षरपुरुषोत्तमाभिवन्दनार्थं सकलाक्षरमुक्ताभिवन्दनार्थं च गन्धाक्षरपुष्पाणि समर्पयामि नमस्करोमि। पुष्प तथा चोखा अक्षर पुरुषोत्तम महाराज पर पधराओ। प्रधान संकल्पः। हवे आ महापूजा विधिनो मुख्य संकल्प शरू थाय छे। तो सर्व यजमानो जमणा हाथमां जळ राखे। नमः परमात्मने श्री स्वामिनारायण परब्रह्म पुरुषोत्तमाय तत्सत्। अद्य ब्रह्मणो द्वितीये परार्धे श्री श्वेतवाराह कल्पे सप्तमे वैवस्वतमन्वन्तरे अष्टाविंशतितमे कलियुगे कलिप्रथमचरणे भूर्लोके जम्बुद्वीपे भरतखण्डे भारतवर्षे आर्यावर्तान्तर्गत ब्रह्मावर्तैकदेशे पुण्यभूमौ अमुकराज्ये अमुकनगरे अस्मिन् अमुकमहाशुभस्थाने मासोत्तमे मासे अमुकमासे अमुकपक्षे शुभपुण्यतिथौ अमुकतिथौ अमुकवासरे सर्वेषु ग्रहेषु यथायथं राशिस्थानस्थितेषु सत्सु भक्तानां नामानि दीयन्ते। सांगं सपरिवारं तत्तन्नगरवास्तव्यानां तत्तन्नाम्नां भक्तानाम् अत्र उपस्थितानामनुपस्थितानां च सर्वेषां सत्संगिनां साधूनां पार्षदानां साधकानां समस्तगुणातीतमण्डलभक्तानां। हवे અહીંથી જે રીતે બોલવામાં આવે તે રીતે બોલો। मम तथा च आत्मनः वेदोक्त पुण्यफल प्राप्ति अर्थम कायिक वाचिक मानसिक कर्मदोष परिहार अर्थम आध्यात्मिक आधिभौतिक आधिदैविक त्रिविध ताप उपशमन अर्थम लोके सभायां राजद्वारे धर्मक्षेत्रे कृषिक्षेत्रे व्यापारक्षेत्रे उद्योगक्षेत्रे अभ्यासक्षेत्रे स्वे स्वे कर्मणि यशो विजय लाभ
धन धान्य आदि प्राप्ति अर्थम शरीरे गृहे च दोष रोग क्लेश भय उच्चाट व्याधि आदि विनाश अर्थम गृहे देवालये च अप्राप्त लक्ष्मी प्राप्ति अर्थम प्राप्त लक्ष्मी चिरकाल संरक्षण अर्थम धर्म अर्थ काम मोक्ष फल प्राप्ति अर्थम अक्षर पुरुषोत्तम सिद्धांत साक्षात्कार अर्थम अक्षर रूपता प्राप्ति पूर्वक पुरुषोत्तम सहजानंद भक्ति अर्थम दास भाव दिव्य दृष्टि सुहृद्भाव आदि प्राप्ति अर्थम परब्रह्म श्री स्वामिनारायण गुरुहरि श्री प्रमुख स्वामी महाराज प्रकट गुरुहरि श्री महंत स्वामी महाराज प्रसन्नता प्राप्ति अर्थम सर्व अभिलाष सिद्धि अर्थम यथा ज्ञानेन यथा मिलितोपचार द्रव्यैः ध्यानावाहनादि षोडशोपचारैः अन्योपचारैश्च अमुक निमित्ते श्री महापूजाख्यं कर्म अहं करिष्ये। जळ नीचे पधराओ। दिग्रक्षणम डाबा हाथमां चोखा लई तेनी उपर जमणो हाथ ढांको। व्याप्ताः सर्वा दिशो याभ्यां तावहमभिचिन्तये प्रकुरुतं दिशो दिव्या अक्षर पुरुषोत्तमौ। हवे जे दिशाનું નામ બોલાય તે દિશામાં ચોખાના બે દાણા પધરાવો। ઓમ પૂર્વામ અક્ષર પુરુષોત્તમો રક્ષતુ, ઓમ દક્ષિણામ અક્ષર પુરુષોત્તમો રક્ષતુ, ઓમ પશ્ચિમામ અક્ષર પુરુષોત્તમો રક્ષતુ, ઓમ ઉત્તરામ અક્ષર પુરુષોત્તમો રક્ષતુ, ઓમ ઊર્ધ્વમ અક્ષર પુરુષોત્તમો રક્ષતુ, ઓમ અધઃ અક્ષર પુરુષોત્તમો રક્ષતુ। ચારે બાજુ ચોખા પધરાવી વંદન કરો। કલશોપસ્થાપનમ જળ ભરી કળશનું સ્થાપન કરો। જમણા હાથે કળશનો સ્પર્શ કરી તેમાં ભગવાન સ્વામિનારાયણ, અક્ષરમૂર્તિ ગુણાતીતાનંદ સ્વામી તથા બ્રહ્મ સ્વરૂપ ગુરુઓએ પ્રસાદીભૂત કરેલ નદીઓનું તથા પવિત્ર તીર્થોનું આહ્વાન કરો। કલશઃ સજલઃ શુદ્ધઃ પૂજાયાં સ્થાપિતઃ શુભઃ આવાહ્યે સર્વતીર્થાની ત્વત્પૂતાનિ તજ્જલે। ઓમ બ્રહ્મપુત્રા ઉન્મત્તગંગા તાપી મહી સાબરમતી માલિની ઉતાવલી गोमण्डली फल्गु गोमती सहस्रधाराः कुण्डाश्च जलेऽस्मिन् सन्निधिं कुरुत। ॐ श्री स्वामिनारायणाय नमः। अक्षरपुरुषोत्तमाय नमः। कलशे सर्वतीर्थानि आह्वाय पुष्पाणि अक्षतांश्च समर्पयामि। कलशमां पुष्प तथा चोखा पधरावो। मार्जनम कलशनु प्रसादीभूत जळ जळपात्रमां उमेरो अने ते जळनु पूजा सामग्री तथा शरीर पर प्रोक्षण करो। निर्दोषं पावनं दिव्यं त्वत्प्रसादितवारिणा भवेत् सुखमयं सर्वं अक्षरपुरुषोत्तम। ओम श्री स्वामिनारायणाय नमः। अक्षरपुरुषोत्तमाय नमः। मार्जनं करोमि। दीपादि उपस्थापनम। हवे महापूजाना उपयोग माटे
दीप, शंख तथा घंटने यथास्थाने मूकी पुष्प तथा अक्षतथी વધાવો। दीपो घृतमयो दीप्तः, शंखः पयः प्रपूरितः, मधुरनाद घंटा च पूजायां स्थापिता मुदा। ओम श्री स्वामिनारायणाय नमः। अक्षरपुरुषोत्तमाय नमः। घृतदीपं पयः पूरितं शंखं घंटां च उपस्थापयामि। श्री स्वामिनारायण पूजनम्। न्यासविधिः। मंत्र द्वारा प्रथम करन्यास करीने हाथनी आंगळीओने ब्रह्मभावथी पवित्र करीए। त्यारबाद ते आंगळीओ वडे वैदिक मंत्रों द्वारा अथवा त्रयोदशाक्षर मंत्र द्वारा अंगन्यासथी आपणा मुख्य 6 अंगोने ब्रह्मभावथी पवित्र करीए। संकल्पः। जमणा हाथमां जळ धारण करी राखो। अक्षर ब्रह्म भावेन संस्कर्तुं कायमिन्द्रियम्। सहजानंद पूजार्थं न्यासो विधीयते मया। ओम महापूजाधिकार प्राप्त्यर्थं त्रयोदशाक्षर मंत्रेण करन्यासान् तथा च अक्षर ब्रह्म माहात्म्य मंत्रैः त्रयोदशाक्षर मंत्रेण वा षडंगन्यासान् अहं करिष्ये। जळ नीचे पधराओ। ओम अक्षरमहं पुरुषोत्तम दासोऽस्मीति त्रयोदशाक्षर मंत्रस्य प्रकटाक्षर ब्रह्म गुणातीतो गुरुः ऋषिः परब्रह्म पुरुषोत्तमः स्वामिनारायणो देवता। करन्यासे विनियोगः। करन्यासाः। ओम अक्षरमिति अंगुष्ठाभ्यां नमः। ओम अहमिति तर्जनीभ्यां नमः। ओम पुरुषोत्तमेति मध्यमाभ्यां नमः। ओम दास इति अनामिकाभ्यां नमः। ओम अस्मीति कनिष्ठिकाभ्यां नमः। ओम अक्षरमहं पुरुषोत्तमदासोऽस्मीति करतलकरपृष्ठाभ्यां नमः। षडंगन्यासाः। जे अंगનું નામ બોલાય તે અંગનો જમણા હાથે સ્પર્શ કરો। હૃદયે ब्रह्मभावभरो भूयाद्। हृदय निर्झरो मम निष्ठया झङ्कृतो नित्यम् अक्षरपुरुषोत्तमे। ओम अक्षरमहं पुरुषोत्तमदासोऽस्मीति हृदयाय नमः। शिरसि मननं निश्चयो मेधा प्रज्ञा च चिन्तनं स्मृतिः। सर्वं ब्रह्ममयं भूयात् सहजानन्दभक्तये। ओम अक्षरमहं पुरुषोत्तमदासोऽस्मीति शिरसे स्वाहा। शिखायां दिव्यभावे ब्रह्मभावे दासभावेन वर्तने। हरौ गुरौ च सत्संगे बद्धशिखोऽस्मि निश्चये। ओम अक्षरमहं पुरुषोत्तमदासोऽस्मीति शिखायै वषट्। बाह्वोः सेवायां परिचर्यायां ब्रह्म परमब्रह्मणोः तत्समाश्रितभक्तानां बाहु मे भवतां सदा। ओम अक्षरमहं पुरुषोत्तमदासोऽस्मीति कवचाय हूँ। नेत्रयोः बन्ने नेत्रो। स्थलादौ स्थावरे नित्यं जलादौ जंगमे तथा। सर्वदेहिषु पश्येयम् अक्षरपुरुषोत्तमम्।
ओमक्षरमहं पुरुषोत्तमदासोऽस्मीति नेत्राभ्यां वौषट। जमणा हाथनी पहली बे आंगળી डाबा हाथनी मुठ्ठीमां રાખો। अस्त्राय मानात् कामात् तथा लोभात् क्रोधादीर्ष्यादितस्तथा ब्रह्मभावास्त्र सामर्थ्यं रक्षेन्मां पुरुषोत्तम। ओम अक्षरमहं पुरुषोत्तमदासोऽस्मीति अस्त्राय फट् फट् फट्। अथ विविधोपचार पूजन विधिः तत्रादौ ध्यानम्। हृदयमां विराजमान अक्षर पुरुषोत्तम महाराजનું પૂજામાં આવાહન કરતા પૂર્વે તેમના સ્વરૂપનું ધ્યાન કરો। મનોમન પરબ્રહ્મ સ્વામિનારાયણ તથા પ્રત્યક્ષ ગુરુહરિનું સ્મરણ કરો। ધ્યાયામિ પરમાનંદમ અક્ષર પુરુષોત્તમમ દિવ્યમ દિવ્યગુણોપેતમ दिव्याभं दिव्यविग्रहम्। ॐ श्री स्वामिनारायणाय नमः। अक्षरपुरुषोत्तमाय नमः। ध्यायामि मनसा पूजयामि च आवाहनं स्थापनं च। हवे धाम धामी अने मुक्तोनुं आवाहन तथा स्थापन करिए। उत्तिष्ठ सहजानंद श्रीहरे पुरुषोत्तम गुणातीताक्षर ब्रह्मन् उत्तिष्ठ कृपया गुरो। आगम्यतां हि पूजार्थम् आगम्यतां मदात्मतः सान्निध्याद्दर्शनाद्दिव्यात् सौभाग्यं वर्धते मम। डाबा हाथमां चोखा राखी प्रत्येक नामना अंते जमणा हाथे चोखाना 2 दाणा पधराओ अने साथे आवाहयामी स्थापयामी एम उच्च स्वरे बोलो। मध्ये अवतारिणं परब्रह्म श्री स्वामिनारायणम् आवाहयामी स्थापयामी। वामबाहौ अक्षर ब्रह्म श्री गुणातीतानंद स्वामी महाराजम् आवाहयामी स्थापयामी। पूर्वे ब्रह्मस्वरूप श्री भगतजी महाराजम् आवाहयामी स्थापयामी। दक्षिणे ब्रह्मस्वरूप श्री शास्त्रीजी महाराजम् आवाहयामी स्थापयामी। पश्चिमे ब्रह्मस्वरूप श्री योगीजी महाराजम् आवाहयामी स्थापयामी। उत्तरे ब्रह्मस्वरूप श्री प्रमुख स्वामी महाराजम् आवाहयामी स्थापयामी। अग्नौ प्रकट ब्रह्मस्वरूप श्री महंत स्वामी महाराजम् आवाहयामी स्थापयामी। पूर्वे श्री रामानंदं मुक्तानंदं च आवाहयामी स्थापयामी। अग्नौ श्री गोपालानंदं नित्यानंदं च आवाहयामी स्थापयामी। दक्षिणे श्री निष्कुलानंदं कृपानंदं च आवाहयामी स्थापयामी। नैऋत्ये श्री ब्रह्मानंदं प्रेमानंदं च आवाहयामी स्थापयामी। पश्चिमे श्री स्वरूपानंदं सच्चिदानंदं च आवाहयामी स्थापयामी। वायव्ये श्री आत्मानंदं रामदासं च आवाहयामी स्थापयामी। उत्तरे श्री निरंजनानंदं विधात्रानंदं च आवाहयामी स्थापयामी। ईशाने श्री वासुदेवानंदं मुकुंदानंदं च आवाहयामी स्थापयामी। पूर्वे श्री धर्मं भक्तिं च आवाहयामी स्थापयामी। अग्नौ श्री आनंदानंदं शुकानंदं च आवाहयामी स्थापयामी। दक्षिणे श्री स्वयं प्रकाशानंदं महानुभावानंदं च आवाहयामी स्थापयामी। नैऋत्ये श्री विज्ञानानंदं पर्वतभाई संज्ञं च आवाहयामी स्थापयामी।
पश्चिमे श्री गोवर्धनभाई संज्ञम् उत्तमनृपं च आवाहयामि स्थापयामि। वायव्ये श्री झीणाभाई संज्ञम् काशीदासं च आवाहयामि स्थापयामि। उत्तरे श्री कल्याणभाई संज्ञम् झागाभक्तं च आवाहयामि स्थापयामि। ईशाने श्री विज्ञानदासं निर्गुणदासं च आवाहयामि स्थापयामि। पूर्वाग्निमध्ये श्री मत्स्यं कूर्मं च आवाहयामि स्थापयामि। अग्निदक्षिणमध्ये श्री वराहं नृसिंहं च आवाहयामि स्थापयामि। दक्षिणनैऋत्यमध्ये श्री वामनं परशुरामं च आवाहयामि स्थापयामि। नैऋत्यपश्चिममध्ये श्री बुद्धं कल्किं च आवाहयामि स्थापयामि। पश्चिमवायव्यमध्ये श्री कपिलं व्यासं च आवाहयामि स्थापयामि। वायव्योत्तरमध्ये श्री रघुवीरमयोध्याप्रसादं च आवाहयामि स्थापयामि। उत्तरेशानमध्ये श्री गणपतिम् इन्द्रादिदिक्पालान् च आवाहयामि स्थापयामि। ईशानपूर्वमध्ये अवशिष्टव्यूहविभवं गुणातीतमण्डलं च आवाहयामि स्थापयामि। पूर्वे श्री सूर्यम् आवाहयामि स्थापयामि। अग्नौ श्री ब्रह्माणम् आवाहयामि स्थापयामि। दक्षिणे श्री विष्णुम् आवाहयामि स्थापयामि। नैऋत्ये श्री सीतारामम् आवाहयामि स्थापयामि। पश्चिमे श्री लक्ष्मीनारायणम् आवाहयामि स्थापयामि। वायव्ये श्री नरनारायणम् आवाहयामि स्थापयामि। उत्तरे श्री राधाकृष्णम् आवाहयामि स्थापयामि। ईशाने श्री गौरीमहेशम् आवाहयामि स्थापयामि। पूर्वद्वारे श्री सोमं शूरं च आवाहयामि स्थापयामि। दक्षिणद्वारे श्री कुबेरं यौवनं च आवाहयामि स्थापयामि। पश्चिमद्वारे श्री रत्नजितं नाञ्जभक्तं च आवाहयामि स्थापयामि। उत्तरद्वारे श्री खट्वाङ्गं भृगुजितं च आवाहयामि स्थापयामि। आवाहिताः सर्वे सुप्रतिष्ठिताः भवन्तु। आसनम्। તરભાણામાં તુલસી પત્ર ઉપર અક્ષર પુરુષોત્તમ મહારાજને પધરાવી ચોખાથી વધાવો. આસનમ સુંદરમ દિવ્યમ સાક્ષત તુલસીદલમ અર્પ્યતે ભક્તિભાવેન બ્રહ્મણે પરબ્રહ્મણે. ઓમ શ્રી સ્વામિનારાયણાય નમઃ. અક્ષર પુરુષોત્તમાય નમઃ. આસનમ સમર્પયામિ. આસનાર્થે અક્ષતાન તુલસીદલમ ચ સમર્પયામિ. પાદ્યમ. ચંદનયુક્ત જળથી અક્ષર પુરુષોત્તમ મહારાજના ચરણ પખાળો. નિર્મલમ સમશીતોષ્ણમ પાદ્યમ પાપ વિનાશકમ પાદયોરર્પ્યતે ભક્ત્યા બ્રહ્મણે પરબ્રહ્મણે. ઓમ શ્રી સ્વામિનારાયણાય નમઃ. અક્ષર પુરુષોત્તમાય નમઃ. પાદયોઃ પાદ્યમ સમર્પયામિ. અર્ઘ્યમ. ચંદન, ચોખા અને પુષ્પયુક્ત જળ વડે અક્ષર પુરુષોત્તમ મહારાજને અર્ઘ્ય આપો. ચંદન સુમનો ગંધમ અક્ષતૈર્મિલિતમ તથા અર્ઘ્યમ સમર્પ્યતે ભક્ત્યા બ્રહ્મણે પરબ્રહ્મણે. ઓમ શ્રી સ્વામિનારાયણાય નમઃ. અક્ષર પુરુષોત્તમાય નમઃ. હસ્તયોઃ અર્ઘ્યમ સમર્પયામિ. આચમનીયમ. અક્ષર પુરુષોત્તમ મહારાજને જળનું આચમન કરાવો. નિર્મલમ ભાવશુદ્ધમ યદ
यच्च तृप्तिकरं शुभम् आचमनीयमानीतं ब्रह्मणे परब्रह्मणे। ॐ श्री स्वामिनारायणाय नमः। अक्षरपुरुषोत्तमाय नमः। मुखे आचमनीयं समर्पयामि। स्नानम्। अक्षर पुरुषोत्तम महाराज ने जल वडे स्नान कराओ। सरित्सरः समुद्राश्च संसृष्टा येन सर्जने स्नानं समर्प्यते तस्मै ब्रह्मणे परब्रह्मणे। ॐ श्री स्वामिनारायणाय नमः। अक्षरपुरुषोत्तमाय नमः। सर्वांगे स्नानं समर्पयामि। एकतंत्रेण मिलितपंचामृतस्नानविधिः। अक्षर पुरुषोत्तम महाराज ने पंचामृत थी स्नान कराओ। दुग्धेन दधिना भूरि घृतेन मधुना तथा शर्करयार्प्यते स्नानं ब्रह्मणे परब्रह्मणे। ॐ श्री स्वामिनारायणाय नमः। अक्षरपुरुषोत्तमाय नमः। एकतंत्रेण मिलितपंचामृतस्नानं समर्पयामि। शुद्धोदकस्नानम्। अक्षर पुरुषोत्तम महाराज ने शुद्ध जल थी स्नान कराओ। उदकं पवितं शुद्धं प्रभूतं निर्मलं प्रियं स्नानार्थमर्पितं भक्त्या ब्रह्मणे परब्रह्मणे। ॐ श्री स्वामिनारायणाय नमः। अक्षरपुरुषोत्तमाय नमः। शुद्धोदकस्नानं समर्पयामि। शुद्धोदकस्नानान्ते आचमनीयं समर्पयामि। अक्षर पुरुषोत्तम महाराज ने રૂમાલ થી લૂછી દે સ્વસ્થાને પધરાવો અને શુદ્ધ જળની એક આચમની તરભાણામાં આચમન રૂપે પધરાવો. વસ્ત્રમ. અક્ષર પુરુષોત્તમ મહારાજને વસ્ત્ર ધારણ કરાવો અથવા નાડાછડી અર્પણ કરો. દર્શનસ્યાનુકૂલ્યાય વિવિધવર્ણ સંયુતમ વસ્ત્રમ સમર્પ્યતે ભક્ત્યા બ્રહ્મણે પરબ્રહ્મણે. ઓમ શ્રી સ્વામિનારાયણાય નમઃ. અક્ષરપુરુષોત્તમાય નમઃ. વસ્ત્રોપવસ્ત્રમ સમર્પયામિ. ચંદનમ. અક્ષર પુરુષોત્તમ મહારાજ તથા સર્વમુક્તોને ચંદનના ચાંદલા કરો. કેસરમિશ્રિતમ શીતમ અર્ચનાનંદદમ મૃદુ ચંદનમર્પ્યતે ભક્ત્યા બ્રહ્મણે પરબ્રહ્મણે. ઓમ શ્રી સ્વામિનારાયણાય નમઃ. અક્ષરપુરુષોત્તમાય નમઃ. ચંદનમ સમર્પયામિ. અક્ષતાઃ. અક્ષર પુરુષોત્તમ મહારાજ ઉપર ચોખા પધરાવો. અખંડિતાક્ષતા શુભ્રા અખંડ ભક્તયે હૃદિ ભક્ત્યા સમર્પ્યતે શુદ્ધા બ્રહ્મણે પરબ્રહ્મણે. ઓમ શ્રી સ્વામિનારાયણાય નમઃ. અક્ષરપુરુષોત્તમાય નમઃ. અક્ષતાન સમર્પયામિ. પુષ્પમ. અક્ષર પુરુષોત્તમ મહારાજ ઉપર પુષ્પ પધરાવો. પાટલમુદ્ગરાદીની કર્ણિકારમ ચ મલ્લિકાઃ અર્પ્યન્તે રમ્ય પુષ્પાણિ બ્રહ્મણે પરબ્રહ્મણે. ઓમ શ્રી સ્વામિનારાયણાય નમઃ. અક્ષરપુરુષોત્તમાય નમઃ. પુષ્પાણિ સમર્પયામિ.
तुलसीदलार्पणम्। अक्षर पुरुषोत्तम महाराज ने तुलसी अर्पण करो। सर्वसुखकरी पूता सुमञ्जुला सुमञ्जरी, अर्प्यते तुलसी भक्त्या ब्रह्मणे परब्रह्मणे। ॐ श्री स्वामिनारायणाय नमः। अक्षरपुरुषोत्तमाय नमः। तुलसीदलं समर्पयामि। सौभाग्यद्रव्यम्। अक्षर पुरुषोत्तम महाराज ने हळदर, अबीर, गुलाल अने कंकुवाळुं पुष्प अर्पण करो। गुलालं कुंकुमं रक्तं हरिद्रापीतवर्णिका, अर्प्यते धवलाबीरं ब्रह्मणे परब्रह्मणे। ॐ श्री स्वामिनारायणाय नमः। अक्षरपुरुषोत्तमाय नमः। सौभाग्यद्रव्यं समर्पयामि। धूपः। अक्षरपुरुषोत्तमाय नमः। धूपम् आघ्रापयामि। दीपः। अक्षर पुरुषोत्तम महाराज ने दीप अर्पण करो। अक्षर पुरुषोत्तमाय नमः। दीपं प्रयच्छामि। दर्शनम्। अक्षर पुरुषोत्तम महाराजना भावथी दर्शन करो। दिव्या दिव्या सुदिव्या सकल शुभकरी, देह दीप्ति सुदिव्या, रम्या रम्या सुरम्या, तव मुख कमले राजते श्री सुरम्या। भव्या भव्या सुभव्या विलसति परमा तेत्र कीर्ति सुभव्या। धन्या धन्याद्य दृष्टिर्नयन विषयतां प्राप्य वो मे सुधन्या। ॐ श्री स्वामिनारायणाय नमः। अक्षरपुरुषोत्तमाय नमः। दिव्यस्वरूपं विलोकयामि। नैवेद्यम्। चंदन अने पुष्पथी थाळનું પૂજન કરી, જળ છાંટી, તુલસી પત્ર થાળમાં મૂકીને, અસ્ત્ર મુદ્રાથી નૈવેદ્યનું રક્ષણ કરીને, ધેનુ મુદ્રા દર્શાવી નૈવેદ્યને અમૃતમય બનાવી અક્ષર પુરુષોત્તમ મહારાજને અર્પણ કરો. સુપાચ્યમ સરસં પથ્યમ સુસ્વાદુ વિવિધમ તથા નૈવેદ્યમર્પ્યતે ભક્ત્યા ब्रह्मणे परब्रह्मणे. ओम श्री स्वामिनारायणाय नमः. अक्षरपुरुषोत्तमाय नमः. नैवेद्यं निवेदयामि. અહીં આવજો છોગલાધારી એ થાળનું ગાન કરવું. હસ્તપ્રક્ષાલનં સમર્પયામિ. મુખપ્રક્ષાલનં સમર્પયામિ. आचमनीयं समर्पयामि. करोद्वर्तनार्थे चन्दनं समर्पयामि. मुखवासार्थे ताम्बूलम्. अक्षर पुरुषोत्तम महाराज ने पान बीड़ा अथवा तज, एलची, लविंग, सोपारी इत्यादि मुखवास धराओ. खदिरैलादि संयुक्तम् नागवल्लीदलावृतम् ताम्बूलमर्प्यते भक्त्या ब्रह्मणे परब्रह्मणे. ओम श्री स्वामिनारायणाय नमः. अक्षरपुरुषोत्तमाय नमः. ताम्बूलं समर्पयामि. फलम्. अक्षर पुरुषोत्तम महाराज ने फल अर्पण करो. सफलं जीवनं भूयात् त्वत्प्रसादफलेन मे. फलं समर्प्यते भक्त्या ब्रह्मणे परब्रह्मणे.
अनेन फलदानेन फलदोस्तु सदा मम। ॐ श्री स्वामिनारायणाय नमः। अक्षरपुरुषोत्तमाय नमः। फलं समर्पयामि। दक्षिणा। हवे यजमान भक्तो आ विधि निमित्ते यथाशक्ति यथाश्रद्धा दक्षिणानो संकल्प करे। जमणा हाथमां जळ राखे। सुवर्णं द्रविणं वापि यथाशक्तिधराधनम् अर्प्यते भक्तिभावेन ब्रह्मणे परब्रह्मणे। ॐ श्री स्वामिनारायणाय नमः। अक्षरपुरुषोत्तमाय नमः। सुवर्णपुष्पदक्षिणां समर्पयामि। जळ नीचे पधरावो। राजोपचाराः। अक्षर पुरुषोत्तम महाराज ने राजा महाराजा ने योग्य उपचारो अर्पण करो। दिव्या राजोपचाराये दण्डच्छत्रादयः शुभाः अर्प्यन्ते भक्तिभावेन ब्रह्मणे परब्रह्मणे। ॐ श्री स्वामिनारायणाय नमः। अक्षरपुरुषोत्तमाय नमः। राजोपचारार्थे छत्रं समर्पयामि। चामरयुगलं समर्पयामि। दण्डं समर्पयामि। आदर्शकं समर्पयामि। रत्नखचितपादुकां समर्पयामि। वीणा भेरी मृदङ्ग दुन्दुभिप्रभृतिवाद्यानि नृत्यगीतं वादित्रादिकं समर्पयामि। जपाभिषेकः सहजानन्दनामावलिपाठः। हस्ते जलमादाय। हवे सहजानंद नामावली पाठनो संकल्प करवा जमणा हाथमां जळ राखो। वंदेहं सहजानंदं सर्वानंदप्रदं हरिं कृपाधृतावतारं तं स्वामिनारायणं हृदा। अष्टाधिकं शतं नाम्नां तस्य सर्वावतारिणः। वक्ष्यामि सर्वसिद्ध्यर्थम् अक्षराधिपतेः शुभम्। अस्य अष्टाधिकशतसहजानन्दनामावलिस्तोत्रमन्त्रस्य प्रकटाक्षरब्रह्मगुणातीतो गुरुः ऋषिः अनुष्टुप् छन्दः स्वामिनारायणो देवता अक्षरपुरुषोत्तम इति बीजम् ब्रह्मद्वारकप्राकट्यः इति शक्तिः प्रस्थापितस्वसिद्धान्त इति कीलकम्। अस्य चतुर्वर्गसिद्ध्यर्थे तथा च अमुकामुकसिद्ध्यर्थे जपे विनियोगः। जळ नीचे पधरावी दो। ध्यानम्। हवे अक्षर पुरुषोत्तम महाराजનું ध्यान करिए। सदा चित्ताकर्षं वदनकमलं शान्तिसदनं दयाराशिः साक्षात् भरितकरुणं नेत्रयुगलं प्रसन्नं रम्यं च रसितहसनं दुःखहरणम् अहो ध्येयं दिव्यं सुखद सहजानंद सकलम्। हवे सहजानंद श्रीहरिना कल्याणकारी 108 नामनो जपाभिषेक शरू थाय छे। तो दरेक नामने अंते सौ नमःनो उद्घोष करी चोखाना बे दाणा अक्षर पुरुषोत्तम महाराज पर पधरावे। ओम श्री स्वामिनारायणाय नमः। ओम श्री साक्षादक्षर पुरुषोत्तमाय नमः। ओम श्री परमात्मने नमः। ओम श्री परब्रह्मणे नमः। ओम श्री भगवते नमः।
ॐ श्री पुरुषोत्तमाय नमः। ॐ श्री अक्षरधामवासाय नमः। ॐ श्री दिव्यसुन्दरविग्रहाय नमः। ॐ श्री साकाराय नमः। ॐ श्री द्विभुजाय नमः। ॐ श्री अनादये नमः। ॐ श्री साकाराक्षरसेविताय नमः। ॐ श्री दिव्यासनोपविष्टाय नमः। ॐ श्री अनन्तमुक्तपूजिताय नमः। ॐ श्री सर्वकरणशक्ताय नमः। ॐ श्री समर्थाय नमः। ॐ श्री भक्तिनन्दनाय नमः। ॐ श्री दिव्यजन्मने नमः। ॐ श्री महाराजाय नमः। ॐ श्री दिव्यकर्मणे नमः। ॐ श्री महामतये नमः। ॐ श्री नारायणाय नमः। ॐ श्री घनश्यामाय नमः। ॐ श्री नीलकण्ठाय नमः। ॐ श्री तपःप्रियाय नमः। ॐ श्री अनासक्ताय नमः। ॐ श्री तपस्विने नमः। ॐ श्री अलिप्ताय नमः। ॐ श्री भक्तवत्सलाय नमः। ॐ श्री नैकमोक्षार्थयात्राय नमः। ॐ श्री सर्वात्मने नमः। ॐ श्री दिव्यताप्रदाय नमः। ॐ श्री स्वेच्छाधृतावताराय नमः। ॐ श्री सर्वावतारकारणाय नमः। ॐ श्री ईश्वरेशाय नमः। ॐ श्री स्वयं सिद्धाय नमः। ॐ श्री भक्तसङ्कल्पपूरकाय नमः। ॐ श्री सन्तीर्णसरयूवारये नमः। ॐ श्री हिमगिरिवनप्रियाय नमः। ॐ श्री पुलहाश्रमवासिने नमः। ॐ श्री पवित्रीकृतमानसाय नमः। ॐ श्री साक्षराय नमः। ॐ श्री सहजानन्दाय नमः। ॐ श्री सर्वानन्दप्रदाय नमः। ॐ श्री प्रभवे नमः। ॐ श्री प्रणीतदिव्यसत्सङ्गाय नमः। ॐ श्री हरिकृष्णाय नमः। ॐ श्री सुखाश्रयाय नमः। ॐ श्री सर्वज्ञाय नमः। ॐ श्री सर्वकर्त्रे नमः। ॐ श्री सर्वभर्त्रे नमः। ॐ श्री नियामकाय नमः। ॐ श्री सदा सर्वसमुत्पृष्टाय नमः। ॐ श्री शाश्वतशान्तिदायकाय नमः। ॐ श्री धर्मसुताय नमः। ॐ श्री सदाचारिणे नमः। ॐ श्री सदाचारप्रवर्तकाय नमः। ॐ श्री सधर्मभक्तिसङ्गोक्त्रे नमः। ॐ श्री दुराचारविदारकाय नमः। ॐ श्री दयालवे नमः। ॐ श्री कोमलात्मने नमः। ॐ श्री परदुःखासहाय नमः। ॐ श्री मृदवे नमः। ॐ श्री सन्त्यक्तसर्वथा नमः। ॐ श्री हिंसावर्जितयागकृते नमः। ॐ श्री सकलवेदवेद्याय नमः। ॐ श्री वेदसत्यार्थबोधकाय नमः। ॐ श्री वेदज्ञाय नमः। ॐ श्री वेदसाराय नमः। ॐ श्री वैदिकधर्मरक्षकाय नमः। ॐ श्री दिव्यचेष्टाचरित्राय नमः। ॐ श्री सर्वकारणकारणाय नमः। ॐ श्री अन्तर्यामिणे नमः। ॐ श्री सदादिव्याय नमः। ॐ श्री ब्रह्माधीशाय नमः। ॐ श्री परात्पराय नमः। ॐ श्री दर्शिताक्षरभेदाय नमः। ॐ श्री जीवेशभेददर्शकाय नमः। ॐ श्री मायानियामकाय नमः। ॐ श्री पञ्चतत्त्वप्रकाशकाय नमः। ॐ श्री सर्वकल्याणकारिणे नमः।
ॐ श्री सर्वकर्मफलप्रदाय नमः। ॐ श्री सकलचेतनोपास्याय नमः। ॐ श्री शुद्धोपासनबोधकाय नमः। ॐ श्री अक्षराधिपतये नमः। ॐ श्री शुद्धाय नमः। ॐ श्री शुद्धभक्तिप्रवर्तकाय नमः। ॐ श्री स्वामिनारायणेत्याख्य दिव्यमन्त्रप्रदायकाय नमः। ॐ श्री स्वप्रतिमा प्रतिष्ठाकृते नमः। ॐ श्री स्वसम्प्रदायकारकाय नमः। ॐ श्री प्रस्थापितस्वसिद्धान्ताय नमः। ॐ श्री ब्रह्मज्ञानप्रकाशकाय नमः। ॐ श्री गुणातीतोक्तमाहात्म्याय नमः। ॐ श्री अक्षरात्मैक्यप्रबोधकाय नमः। ॐ श्री मूलाक्षरगुणातीतस्वरूपपरिचायकाय नमः। ॐ श्री भक्तिलभ्याय नमः। ॐ श्री कृपासाध्याय नमः। ॐ श्री भक्तदोषनिवारकाय नमः। ॐ श्री शास्त्रिस्थापितसब्रह्मधातुमूर्तये नमः। ॐ श्री अलौकिकाय नमः। ॐ श्री ब्रह्मद्वारकप्राकट्याय नमः। ॐ श्री सम्यगक्षरसंस्थिताय नमः। ॐ श्री समाधिकारकाय नमः। ॐ श्री निखिलपापनाशकाय नमः। ॐ श्री सर्वतन्त्रस्वतन्त्राय नमः। ॐ श्री मायिकगुणवर्जिताय नमः। ॐ श्री दिव्यानन्तगुणाय नमः। હવે શ્રીહરિના છેલ્લા 108મા નામ મંત્રના પ્રારંભમાં લાંબો શ્વાસ ભરી ઓમકારનો દીર્ઘનાદ કરીએ. ઓ શ્રી અનંત નામને નમઃ. ॐ श्री अक्षरपुरुषोत्तम महाराजाय नमः। ॐ श्री गुणातीतानंद स्वामी महाराजाय नमः। ॐ श्री भगतजी महाराजाय नमः। ॐ श्री शास्त्रीजी महाराजाय नमः। ॐ श्री योगीजी महाराजाय नमः। ॐ श्री प्रमुख स्वामी महाराजाय नमः। ॐ श्री महंत स्वामी महाराजाय नमः। नाम्नामष्टाधिकेनैवं शतेन कीर्तितो हरिः। सर्वदुःखविनाशाय दिव्यानन्दाप्तये तथा। इत्थं यः सहजानन्द नामावलिं पठेत् सदा। नूनं तस्मिन् प्रसन्नः स्याद् अक्षरपुरुषोत्तमः। इति साधुभद्रेशदासविरचितम् अष्टाधिकशतसहजानन्दनामावलिस्तोत्रम् सम्पूर्णम्. नामरटनम्. હવે શાશ્વત તથા પ્રાસંગિક સંકલ્પો કરી સ્વામિનારાયણ મહામંત્રની ધૂન કરો. નીરાજનમ. આરતી પ્રગટાવી ચંદન ચોખા પુષ્પથી પૂજન કરી આરતી ઉતારો. ઓજસ્તેજોમયં ભવ્યં દિવ્યં રૂપં તવેક્ષિતું દત્तं નીરાજनं દીપ્तं બ્રહ્મણે પરબ્રહ્મણે. ॐ श्री स्वामिनारायणाय नमः. अक्षरपुरुषोत्तमाय नमः. आरार्तिक्यं समर्पयामि. હવે આરતી ગાન કરીએ. ત્રિવારं જલૈः પ્રદક્ષિણીકૃત્ય પુષ્પૈः અક્ષરપુરુષોત્તમાભિવંદनं કુર્યાत्. તતઃ હસ્तं પ્રક્ષાલયેत्. શંખ જળથી 3 વાર આરતીની પ્રદક્ષિણા કરીને તથા પુષ્પ વડે 1 વાર આરતીની પ્રદક્ષિણા કરીને તે પુષ્પ ભગવાનને અર્પણ કરી દો અને હાથ ધોઈ નાખો.
मन्त्रपुष्पाञ्जलिः। हस्ते पुष्पाणि आदाय जमणा हाथमां पुष्प राखो। विविध पाटल मुद्गर मल्लिका कमल चंपक गंध सुमिश्रितम् कुसुम सुंदर राजित विग्रहम् स्मर मनः पुरुषोत्तममक्षरम्। हरिः ओम् विश्वतश्चक्षुरुतविश्वतो मुखो विश्वतो बाहुरुतविश्वतस्पाता संबाहुभ्यान्धमति सम्पतत्रैर्द्यावा भूमि जनयन् देव एकः। ॐ सहजानन्दाय विद्महे सहाक्षराय धीमहि तन्नो हरिः प्रचोदयात्। ॐ श्री अक्षरपुरुषोत्तमाय भक्तमण्डलसहिताय इमं मन्त्रपुष्पाञ्जलिं समर्पयामि। अक्षर पुरुषोत्तम महाराज ने पुष्पांजलि अर्पण करो। प्रार्थना पूर्वक नमस्काराः। बे हाथ जोड़ीने अक्षर पुरुषोत्तम महाराजनी प्रार्थना करिए। नमस्ते सहजानंद गुणातीत नमोस्तुते। नमोस्तु गुरवे भक्त्या प्रत्यक्ष ब्रह्मणे सदा। अक्षर रूपता यत्र राजते त्वदुपासने। सदैव दिव्य भावश्च नयन गोचरे त्वयि। ॐ श्री स्वामिनारायणाय नमः। अक्षर पुरुषोत्तमाय नमः। प्रार्थनापूर्वक नमस्कारान् समर्पयामि। कर्तृत्वादिमननम्। बे हाथ जोड़ी अक्षर पुरुषोत्तम महाराज ने निरखता तेमना कर्तापणानुं, प्राप्तिनुं तथा राजीपानुं मनन करिए। धर्तासि सर्वकर्तासि हर्तासि सर्वकारण। भर्तासि रक्षितासि त्वम् अक्षर पुरुषोत्तम। क्षमापनम्। हाथ जोड़ीने क्षमा मांगिए। मनसो नवधानान्मे भावदारिद्र्यतस्तथा। अज्ञानादलसत्त्वाद्वा देहभावादिदोषतः। पूजने मत्कृताः सर्वाः क्षम्यन्तां क्षतयस्त्वया। त्वमेव मम सर्वस्वम् अक्षरपुरुषोत्तम। सम्पूर्णतावाचनम्। संकल्पः। जमणा हाथमां जळ राखी महापूजानी पूर्णतानो संकल्प करिए। अपूर्णं पूजने यद्यत् पूर्णं त्वत्कृपया भवेत्। पूर्णः पूर्णत्वदायित्वम् अक्षरपुरुषोत्तम। अद्यात्र मासोत्तमे मासे अमुकमासे अमुकपक्षे अमुकतिथौ अमुकवासरे यथा ज्ञानेन यथा मिलितोपचारद्रव्यैः ध्यानावाहनादि षोडशोपचारैः अन्योपचारैश्च अमुकनिमित्ते मया आचरिते अस्मिन् श्रीमहापूजाख्यकर्मणि यन्यूनातिरिक्तं तत्सर्वं भवतां गुरुवर्याणां वचनात् तथा च सतां वचनात् सर्वं परिपूर्णमस्तु। अस्तु परिपूर्णम्। जळ नीचे पधराओ। अर्पणम्। संकल्पः। हवे अक्षर पुरुषोत्तम महाराजनी प्रसन्नता माटे सर्वकर्म समर्पणनो संकल्प करिए। जमणा हाथमां जळ राखो। कृतं यत्क्रियते यच्च यदेवाग्रे करिष्यते सर्वं समर्प्यते भक्त्या
ब्रह्मणे परब्रह्मणे। ॐ तत्सत्कर्म अक्षरपुरुषोत्तमार्पणमस्तु। अनेन यथाशक्ति यथा ज्ञानेन यथा मिलितोपचारद्रव्यैः ध्यान आवाहन आसन पाद्य अर्घ्य आचमनीय स्नान वस्त्र उपवीत गंध पुष्प धूप दीप नैवेद्य तांबूल दक्षिणा नमस्कार प्रदक्षिणा मंत्रपुष्परूपैः षोडशोपचारैः अन्योपचारैश्च अमुकनिमित्ते कृतेन श्रीमहापूजाख्येन कर्मणा परब्रह्म स्वामिनारायणः अक्षरब्रह्म श्रीगुणातीतानन्दस्वामी गुरुहरिः श्रीप्रमुखस्वामी महाराजः प्रकटगुरुहरिः श्रीमहन्तस्वामी महाराजः आवाहिताक्षरमुक्ताश्च प्रीयन्तां न मम। जल नीचे पधराओ। आशीर्वादाः। यजमान भक्तो पर अक्षर पुरुषोत्तम महाराजना प्रसादीभूत चोखा पधराओ। नश्यतु रोगिणां रोगः क्लेशः क्लेशवतां व्रजेत्। निर्धनः सधनो भूयात् निर्बलः शक्तिमान् भवेत्। माता पिता च पुत्री च मातामहः पितामहः पुत्रः कुटुम्बिनो मित्रं भवेयुः सुखिनः सदा। विसर्जन करवा जमणा हाथमां पुष्प तथा चोखा राखो। हे महाराज, आप आपना अक्षरधाम अने मुक्तमंडल सहित आजे महापूजामां पधार्या छो, तो आ महापूजामां कांई भूलचूक थई होय तो ते बदल क्षमा याचूं छूं। अने हवे आप अमारा हृदयाकाशमां बिराजमान थाओ अने फरी पाछा महापूजामां वहेला वहेला पधारशो। भक्त्यैव दिव्यभावेन पूजा ते समनुष्ठिता। गच्छाथ त्वं मदात्मानम् अक्षरपुरुषोत्तम। समुक्तमण्डलोऽक्षरपुरुषोत्तम महाराजो मदात्मस्थो भवतु। आवाहिताश्चान्ये स्वस्थानं गच्छत। शुभे कर्मणि पुनरागमनमस्तु। पुष्प तथा चोखा अक्षर पुरुषोत्तम महाराज पर पधराओ। प्रासादिक पुष्पादि स्वीकरणम्। पूजाना प्रसादीभूत पुष्प अक्षत अने जल मस्तके चढ़ावीए। स्वीकृत्य पूजने पूतम् पुष्पाक्षतजलादिकम्। धन्यतामेमि निःशङ्कम् अक्षरपुरुषोत्तम। जयस्ते सहजानन्द गुणातीतजयोस्तु ते। जयस्ते विजयो नित्यम्। जयो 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 जयः। सर्वेऽत्र सुखिनः सन्तु। सर्वे सन्तु निरामयाः। सर्वे भद्राणि पश्यन्तु। मा कश्चित् दुःखमाप्नुयात्। ॐ शान्तिः शान्तिः शान्तिः। सुशान्तिर्भवतु। सर्वारिष्टशान्तिर्भवतु। इति श्री स्वामिनारायण महापूजा समाप्ता। श्री स्वामिनारायण भगवाननी जय। अक्षर पुरुषोत्तम महाराजनी जय। गुणातीतानंद स्वामी महाराजनी जय। भगत जी महाराजनी जय। शास्त्री जी महाराजनी जय। योगी जी महाराजनी जय। प्रमुख स्वामी महाराजनी जय। महंत स्वामी महाराजनी जय।